Pede. हरि ओम श्री गुरुभ्यो नमः। लेट्स स्टार्ट। नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। न्यू चैप्टर 7th चैप्टर। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवानुवाच मय्यासक्तमनाः पार्थ। श्री भगवानुवाच मय्यासक्तमनाः पार्थ। योगं युञ्जन्मदाश्रयः। योगं युञ्जन्मदाश्रयः। असंशयं समग्रं माम्। असंशयं समग्रं माम्। यथा ज्ञास्यसि तच्छृणु। यथा ज्ञास्यसि तच्छृणु। श्री भगवानुवाच मय्यासक्तमनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। श्री भगवानुवाच मय्यासक्तमनाः पार्थ। योगं युञ्जन्मदाश्रयः। असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम्। ज्ञानं तेऽहं सविज्ञानम्। इदं वक्ष्याम्यशेषतः। इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत्। यज्ञात्वा नेह भूयोऽन्यत्। ज्ञातव्यमवशिष्यते। ज्ञातव्यमवशिष्यते। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु। मनुष्याणां सहस्रेषु कश्चिद्यततिसिद्धये। कश्चिद्यततिसिद्धये। यततामपि सिद्धानाम्। यततामपि सिद्धानाम्। कश्चिन्मां वेत्ति तत्त्वतः।
कश्चिन्मां वेत्ति तत्त्वतः। मनुष्याणां सहस्रेषु कश्चिद्यततिसिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। मनुष्याणां सहस्रेषु कश्चिद्यततिसिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः। भूमिरापो नलो वायुः। खं मनो बुद्धिरेव च। खं मनो बुद्धिरेव च। अहंकार इति यं मे। अहंकार इति यं मे। भिन्ना प्रकृतिरष्टधा। भिन्ना प्रकृतिरष्टधा। भूमिरापो नलो वायुः। खं मनो बुद्धिरेव च। अहंकार इति यं मे। भिन्ना प्रकृतिरष्टधा। भूमिरापो नलो वायुः। खं मनो बुद्धिरेव च। अहंकार इति यं मे। भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्याम्। अपरेयमितस्त्वन्याम्। प्रकृतिं विद्धि मे पराम्। प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो। जीवभूतां महाबाहो। ययेदं धार्यते जगत्। ययेदं धार्यते जगत्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे मतां। सॉरी, प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो। ययेदं धार्यते जगत्। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतान् महाबाहो। ययेदं धार्यते जगत्। एतद्योनीनि भूतानि। एतद्योनीनि भूतानि। सर्वाणीत्युपधारय। सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः। अहं कृत्स्नस्य जगतः। प्रभवः प्रलयस्तथा। प्रभवः प्रलयस्तथा। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः। प्रभवः प्रलयस्तथा। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः। प्रभवः प्रलयस्तथा। मत्तः
परतरं नान्यत। मत्तः परतरं नान्यत्। किञ्चिदस्ति धनञ्जय। किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतम्। मयि सर्वमिदं प्रोतम्। सूत्रे मणिगणा इव। सूत्रे मणिगणा इव। मत्तः परतरं नान्यत। किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं। सूत्रे मणिगणा इव। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय। रसोऽहमप्सु कौन्तेय। प्रभास्मि शशिसूर्ययोः। प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु। प्रणवः सर्ववेदेषु। शब्दः खे पौरुषं ऋषु। शब्दः खे पौरुषं ऋषु। रसोऽहमप्सु कौन्तेय। प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु। शब्दः खे पौरुषं ऋषु। रसोऽहमप्सु कौन्तेय। प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु। शब्दः खे पौरुषं ऋषु। पुण्यो गन्धः पृथिव्यां च। पुण्यो गन्धः पृथिव्यां च। तेजश्चास्मि विभावसौ। तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु। जीवनं सर्वभूतेषु। तपश्चास्मि तपस्विषु। तपश्चास्मि तपस्विषु। पुण्यो गन्धः पृथिव्यां च। तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु। तपश्चास्मि तपस्विषु। पुण्यो गन्धः पृथिव्यां च। तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु। तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां। बीजं मां सर्वभूतानां। विद्धि पार्थ सनातनम्। विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि। बुद्धिर्बुद्धिमतामस्मि। तेजस्तेजस्विनामहम्। तेजस्तेजस्विनामहम्। बीजं मां सर्वभूतानां। विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि। तेजस्तेजस्विनामहम्।
बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। थँक यू नीताजी. एनी कृष्णा डाउट्स इन दीज श्लोकास? ओके, सो लेट्स गो विथ द प्रैक्टिस देन. सो एनी वॉलंटियर टू स्टार्ट विथ? ओके, सॉरी, आई स्टार्ट. यस. हरि ओम. ओम श्री परमात्मने नमः. अथ सप्तमोऽध्यायः. ज्ञान विज्ञान योगः. श्री भगवानुवाच: मय्यासक्तमनाः पार्थ, योगं युञ्जन्मदाश्रयः. असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु. Yeah, next one. Anybody? I can go. Yeah, please, please. ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यशेषतः. यच्च ज्ञात्वा नेह भूयो. इट्स यज्ञात्वा. यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अविश्वशिष्यते. मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये, यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः. भूमिरापो नलो वायुः, खं मनो बुद्धिरेव च, अहंकार इति यं मे. सॉरी, अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा. सॉरी, डिड आई डू एनी मिस्टेक? नो नो, इट वाज somebody said, somebody said in something in the middle, so I just wanted to. Okay, thank you. अपरेयम् इतस्त्वन्याम् प्रकृतिम् विद्धि मे पराम् जीवभूताम् महाबाहो ययेदम् दार्यते जगत्. एतद्योनीनि भूतानि सर्वाणीत्युपधारय, अहम् कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा. परतरं नान्यत् किञ्चिदस्ति धनञ्जय, मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव. रसोऽहमप्सु कौन्तेय, प्रभास्मि शशिसूर्ययोः. प्रणवः सर्ववेदेषु, शब्दः खे पौरुषं नृषु. या हियर् यू हव् टु ओमिट् दट् विसर्ग, एण्ड् इन्स्टेड् आफ् दट् वी हव् टु स्ट्रेस् दट् स इन् द थर्ड् पाद, एण्ड् इन् फोर्त् पाद इन्स्टेड् आफ् दट् विसर्ग वी हव् टु से her sound from throat, that is pranava sarva vedeshu shabda khe paurusham rushu. Pranava sarva ve sa pranava sarva vedeshu. That her should not come here. Pranava sarva vedeshu.
प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषु राइट पुण्यो गन्तः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बुद्धिर्बुद्धिमतामस्मि दट् वास् ऐ कुड् नेम् So, anybody wants to repeat any of the shloka? Sorry, can I do the eighth one again? Because I did a mistake. Rasohamapsu Kaunteya Prabhasmi Shashi Suryayoho Pranava Sarva Vedeshu Shabdhakhe Paurusham Rushu. So that, instead of that her sound should come from the throat, like Shabda Khe, Shabda Khe Paurusham Rushu, like Shabda Khe Paurusham Rushu. Yeah. Thank you. So anyone wants to repeat any of the shloka? Okay. So then Krishnarpanamastu, we'll close this session and we'll join for Chintana session later on. Thank you, Krishna. Krishna. Hare Krishna. ಇದನ್ನ ಇದು ಮಾಡ್ಬೇಕಲ್ಲ.